अन्यस्य मत्पराः अनन्येनैव योगेन आचायन्तः उपासते। ये तु सर्वाणि कर्माणि तेषामहं समुद्धत्ता रुचु संसारसागरात् भवामि न चिरात्पादा। मय्यावेशितचेतसां मय्येव मन आर्थस्व मयि बुद्धिं निवेशयः निवसिष्यसि मय्येव। अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनुं व्ययः। अभ्यासे यसमर्धोषि कर्तुं मत्यो मत्कर्म मत्कर्म करमो भवः मदर्थमपि कर्माणि पूर्वं सिद्धि भवाप्यसि। ये तु सर्वा